महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नाने पदारुषु विभावसु वद्विभासि त्वद्दत्तया वयुनयेदमदिष्टविश्वम् सुप्तप्रबुद्ध इव नाथ भवत्रपन्नः तस्य प्रवर्ग्य शरणम् तव पादमूलम् विस्मर्यते कृतविदा कथमार्तबन्धो नूनम् विमुष्टमतयस्तव वायुजाते ये त्वाम् भवाप्ये मोक्षणमन्यहेतोः अर्चन्ति कल्पकतरम् गुणभोपभोग्यम् इच्छन्ति यत्स्पर्शितम् निरये पुनॄणाम् या निरवृतस्तनुभृतान् तव पादपद्मध्यानाद्वज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमेहमन्यपि नाथमाभूत किन्त्वन्तकासि ललितात् पतताम् विमानात् भक्तिम् महप्रवहतान् त्वयि मे प्रसङ्गः भूयादनन्तमहतामलाशयानाम् येनान् सोल्बणमरव्यसनम् भवाब्धिम् नेष्ये भुवद्गुणकथामृतपानमत्तः रामो राजमणस्तदा विजयते रामम् रमेशम् भजे रामेणाधिरतानिशादरजगो रामाय तस्मै नमः रामानादिपरायणम् वरदरम् रामस्य दासोऽस्म्यहम् रामे चित्तदयः भवतु मे वो राम उद्धरा। ओम देवदेवोत्तमादे।